सुन्दरकाण्डः प्रथमः सर्गः सागरलङ्घनम्। ततो रावणनीताया सीताया शत्रुकर्षणः येष पदमन्वेष्टुं चारणाचरिते पथि दुष्करं निष्पतिद्वन्द्वं चिकीर्षन् कर्मवानरः समुदग्रशिरोग्रीवो गवां पतिरिवा बभौ अथ वैदूर्यवर्णेषु शाद्वलेषु महाबलः धीरः सरलकल्पेषु विचचार यथा सुखम् द्विजान् वित्रासयन् धीमानुरसा पादपान्हरन् मृगांश्च सुबहून्निघ्नन् प्रवृद्धैव केसरी नीललोहितमाञ्जिष्ठपत्रवर्णैः स्थितासितैः स्वभावविहितैश्चैत्रैर्धातुभिः समलङ्कृतम् कामरूपिभिर्वाविष्ठमभीक्ष्णं सपरिच्छदैः यक्षकिन्नरगन्धर्वैर्देवकल्पैश्च पन्नगैः स तस्य गिरिवर्यस्य तले नागवरायुते तिष्ठन् कपिवरस्तत्राह्रदे नाग इवा बभौ स सूर्याय महेन्द्राय पवनाय स्वयंभुवे भूतेभ्यश्चाञ्जलिं कृत्वा चकारगमने मतिम् अञ्जलिं प्रान्मुखः कुर्वन् पवनायात्मयोनये ततो हि ववृद्धे गन्तुं दक्षिणो दक्षिणान् दिशम् प्लवङ्गप्रवरैर्दृष्टः प्लवने कृतनिश्चयः ववृद्धे रामवृद्ध्यर्थं समुद्रेव पर्वसो निष्प्रमाणशरीरः सन् लिलङ्घ इषुरर्णवं बाहुभ्यां पीडयामास चरणाभ्यां च पर्वतम् स चचालाचलश्चापि मुहूर्तं कपिपीडितः तरूणां पुष्पिताग्राणां सर्वं पुष्पमशातयत् तेन पादपमुक्तेन पुष्पौघेन सुगन्धिना सर्वथा सम्मतशैल बभो पुष्पमयो यथा तेन चोत्तमवीर्येण पीड्यमानः स पर्वतः सलिलं सम्प्रसुस्रावामदं मत्तैव द्विपः पीड्यमानस्तु बलिना महेन्द्रस्तेन पर्वतः रीतिर्निर्वर्तयामास काञ्चनाञ्जनराजतीः मुमोजशिलाः शैलो विशालाः सुमनःशिलाः मध्यमेनार्चिषा जुष्टो धूमराजीरिवानलः गिरिणा पीड्यमानेन पीड्यमानानि सर्वतः गुहाविष्टानि भूतानि विनेदुर्विकृतैश्वरैः स महासत्त्वसन्नाथः शैलपीडानिमित्तचः पृथिवीं पूरयामास दिशश्चोपवनानि च शिरोभिः पृथुभिः सर्पा व्यक्तस्विस्तकलक्षणैः वमन्तः पावकं घोरं ददंशुर्दर्शनैः शिलाः तास्तदा स विषैर्दष्टाः कुपिस्तैस्तैर्महाशिलाः चज्ज्वलुः पावकोद्दीप्ता बिभिदुश्च सहस्रथा यानि चौषधजालानि तस्मिन् जातानि पर्वते विषघ्न्यान्यपि नागानां न शेकुः शमितं विषम् भिद्यते यङ्गिरिर्भूतैरिति मत्वा तपस्विनः त्रस्ता विद्याधरात्तस्मादुत्पेतुः स्त्रीगणैः सह पानभूमिगतं हित्वा हैममासवभाजनं पात्राणि च महार्हाणि करकांश्च हिरण्मयान् लेह्यानुच्छावचान् भक्ष्यान् मांसानि विविधानि च आर्षभानि च चर्माणि खड्गांश्च कनकच्छरोन् कृतकण्ठगुणाक्षीभा रक्तमाल्यानुलेपनाः रक्ताक्षाः पुष्कराक्षाश्च गगनं प्रतिपेदिरे हारनूपुरकेयूर पारिहार्यधरा स्त्रियः विस्मिताः सस्मितास्तस्थुः आकाशे रमणैः सह दर्शयन्तो महाविद्यां विद्याधरमहर्षयः सप्रिया तस्थुराकाशे वीक्षां चक्रुश्च पार्वतं शुश्रुवुश्च तदा शब्दमृषीणां भावितात्मनां चारणानां सिद्धानां स्थितानां विमलेऽम्बरे येष पर्वतसङ्काशो हनुमान् मारुतात्मजः तितीर्षति महावेगः सागरं मकरालयं रामार्थं वानरार्थं च चिकीर्षन् कर्मदुष्करं समुद्रस्य परम्पारं दुष्प्रापं प्राप्तुमिच्छति इति विद्याधरा श्रुत्वा वचस्तेषां तपस्विनां तमप्रमेयं ददृशुः पर्वते वानरषभं दुधुवे च स रोमाणि च कम्पे चाचलोपमः ननाद सुमहानादं स महानिवतो यदः आनुपूर्व्येण वृत्तं च लाङ्गूलं रोमभिश्चितम् उत्पतिष्ठन् विचिक्षेप पक्षिराजैवोरगं तस्य लाङ्गूलमाविद्धमात्तवेगस्य पृष्ठतः तादृशे गरुडेनेव ह्रियमाणो महोरगः बाहूस्तंस्तम्भयामास महापरिघसन्निभौ ससाद च कपिः कट्यां चरणौ सङ्कुचोच च संहृत्य च भुजौ श्रीमान् तथैव च शिरोधरां तेजःसत्त्वं तथा वीर्यमाविवेश च वीर्यवान् मार्गमालोकयन् दूरादूर्ध्वं प्रणिहिते क्षणः रुरोधहृदये प्राणानाकाशमवलोकयन् पद्भ्यां दृढमवस्थानां कृत्वा स कपिकुञ्चरः निकुञ्च कर्णौ हनुमानुत्पतिष्यन् महाबलः
वानरान् वानरश्रेष्ठ इदं वचनमब्रवीत् यथा राघव निर्मुक्तः शरः श्वसनविक्रमः गच्छेतद्वत् कमिष्यामि लङ्कां रावणपालितां न हि द्रक्ष्यामि यदि तां लङ्कायां जनकात्मजाम् अनेनैव हि वेगेन गमिष्यामि सुरालयम् यदि वा त्रिदिवे सीतां न द्रक्ष्यामि कृतश्रमः बद्ध्वा राक्षसराजानामानयिष्यामि रावणं सर्वथा कृतकार्योऽहमेष्यामि सह सीतया आनयिष्यामि वालङ्कां समुत्पाट्य स रावणम् एवमुक्त्वा तु हनुमान् वानरान् वानरोत्तमः उत्पपाताथ वेगेन वेगवान् विचारयन् सुपर्णमिव चात्मानं मेने स कपिकुञ्जरः समुत्पतति तस्मिंस्थो वेगात्तेन करोहिणः संहृत्य विटपान् सर्वान् समुत्पेतुः समन्ततः समत्त को यष्टिभकान् पादपान् पुष्पशालिनः उद्वहन्नूर्वेगेन जगाम विमलेऽम्बरे ऊर्वेगोद्धता वृक्षा मुहूर्तं कपिमन्वयोः प्रस्थितं दीर्घमध्वानं स्वबन्धुमिव बान्धवाः तदूर्वेगोन्मथिताः सालाश्चान्ये नगोत्तमाः अनुजग्मुर्हनूमन्तं सैन्या इव महीपतिं स पुष्पिताग्रैर्बहुभिः पादपैरन्वितः कपिः हनुमान् पर्वताकारो बभूवाद्भुतदर्शनः सारवन्तोऽथ ये वृक्षा न्यमज्जन्लावणाम्भसि भयादिव महेन्द्रस्य पर्वतावरुणालये स नानाकुसुमैः कीर्णः कपिसाङ्कुरकोरकैः शुशुभे मेघसङ्काशः कद्योतैरिव पर्वतः विमुक्तास्तस्य वेगेन मुक्त्वा पुष्पाणि ते द्रुमाः अवशीर्यन्त सलिले निवृत्ताः सुहृदो यथा लघुत्वेनोपपन्नं तत् विचित्रं सागरे पतत द्रुमाणां विविधं पुष्पं कपिवायुसमीरितं पुष्पौघेनानुविद्धेन नानवर्णेन वानरः बभौ मेघ इवोद्यन्वै विद्युत्कणविभूषितः तस्य वेगसमाधूतैः पुष्पैस्तोयमदृश्यत ताराभिरभिरामाभिरुदिताभिरिवाम्बरं तस्याम्बरगतौ बाहू ददृशा ते प्रसारितौ प्रवर्ताग्राद्विनिष्क्रान्तौ पञ्चास्याविव पन्नगौ पिबन्निव बभौ श्रीमान् सौर्मिमालं महार्णवं पिपासुरिव चाकाशं ददृशे स महाकपि तस्य विद्युत्प्रभाकारे वायुमार्गानुचारिणः नयने सम्प्रकाशे ते पर्वतस्था विवानलौ पिङ्गे पिङ्गाक्षमुख्यस्य बृहति परिमण्डले चक्षुषी सम्प्रकाशे ते चन्द्रसूर्या विवोदितौ मुखं नासिकया तस्य ताम्रया ताम्रमा बभौ सन्ध्यया समभिस्पृष्टं यथा सूर्यस्य मण्डलं लाङ्गूलञ्च समाविद्धं प्लवमानस्य शोभते अम्बरे वायुपुत्रस्य शक्रध्वज इवोच्छ्रितः लाङ्गूलचक्रेण महान् शुक्लदंश्रो नीलात्मजः व्यरोचत महाप्राज्ञः परिवेशीव भास्करः स्निग्धेशेनाभिताम्रेण रराजस महाकपिः महता दारितेनेव गिरिर्गैरिकधातुना तस्य वानरसिंहस्य प्लवमानस्य सागरं कक्षान्तरगतो वायुः जीमूत इव गर्जति खेयथा नीपतन्तुल्याह्युत्तरान्ताद्विनिसृता दृश्यते सानुबन्धा च तथा स कपिकुञ्जरः तत्पतङ्गसङ्काशो व्यायतः शुशुभे कपिः प्रवृद्ध इव मातङ्गः कक्ष्यया बद्धमानया उपरिष्टाच्छरीरेणाच्छायया चावगाढया सागरे मारुताविष्टा न्योरिवासीत्तदा कपिः यञ्यन्देशं समुद्रस्य जगाम स महाकपिः स तस्योर्वेगेन सोन्माद इव लक्ष्यते सागरस्योर्मिमालानामुरसा शैलवर्ष्मणा अभिघ्नंस्थु महावेगः पप्लुवे स महाकपिः कपिवातश्च बलवान् मेघवातश्च निःसृतः सागरं भीमनिर्घोषं कम्पायामास तुर्भृशं विकर्षन्नूर्मिजालानि बृहन्ति लवणाम्भसः पप्लुवे कपिशार्दूलो विकिरिन्निव रोदसी मेरुमन्दरसङ्काशानुद्गतान् स महार्णवे अत्यक्रामन्महावेगस्तरङ्गान् गणयन्निव तस्य वेगसमुद्धूतं जलं स जलदन्तदा अम्बरस्थं विबभ्राज शारदाभ्रमिवाततं तिमिनक्तझषाः कूर्मा दृश्यन्ते विवृतास्तदा वस्त्रापकर्ष्मान्नेव शरीराणि शरीरिणां प्लवमानं समीक्ष्याथ भुजङ्गाः सागरालयाः व्योम्नितं कपिशार्दूलं सुपर्ण इति मेनिरे 10 योजनविस्तीर्णा 30 योजनमायता
छाया वानरसिंहस्य जले चारुतराभवत् श्वेताभ्रघनराजीव वायुपुत्रानुगामिनी तस्य सा शुशुभे छाया वितता लवणाम्भसि शुशुभे स महातेजा महाकायो महाकपिः वायुमार्गे निरालम्बे पक्षवानिव पर्वतः येनासौ याति बलवान् वेगेन कपिकुञ्जरः तेन मार्गेण सहसा द्रोणीकृत इवार्णवः आपाते पक्षिसङ्खानां पक्षिराज इवा बभौ हनुमान् मेघजालानि प्रकर्षन् मारुतो यथा प्रविच्छन्नभ्रजालानि निष्पतंश्च पुनः पुनः प्रच्छन्नश्च प्रकाशश्च चन्द्रमा इव लक्ष्यते पाण्डरारुणवर्णानि नीलमाञ्जिष्ठकानि च कपिना कृष्यमाणानि महाभ्राणि च काशिरे प्लवमानन्तु तं दृष्ट्वा प्लवगं त्वरितं तदा वरुषुः पुष्पवर्षाणि देवगन्धर्वचारणाः ततापनहिपतं सूर्यः प्लवन्तं वानरेश्वरं त्रिषेवे च तदा वायुरामकार्यार्थसिद्धये ऋषयस्तुष्टुवश्चैनं प्लवमानं विहायसा जगुश्च देवगन्धर्वाः प्राशंसो महागतं नागाश्च तुष्टुवुर्यक्षा रक्षांसि निविबुधाः खगाः प्रेक्ष्याकाशे कपिवरं सहसा विहतक्लमं तस्मिन् प्लवकशार्दूले प्लवमाने हनूमति इक्ष्वाको कुलमानार्थी चिन्तयामास सागरः साहाय्यं वानरेन्द्रस्य यदि नाहं हनूमतः करिष्यामि भविष्यामि सर्ववाच्यो विवक्षता अहमिक्ष्वाकुनाथेन सगरेण विवर्धितः इक्ष्वाकु सचिवश्चायं नावसीदितुमर्हसि तथा माया विधातव्यं विश्रमेत यथा कपिः शेषञ्च मयि विश्रान्तः सुखेनातिप्रतिष्ठति इति कृत्वा मतिं साध्वीं समुद्रश्चन्नमम्भसि हिरण्यनाभं मैनाकमुवाच गिरिसत्तमं स्वमिहासुरसङ्घानां पातालतलवासिनां देवराज्ञा गिरिश्रेष्ठा परिगः सन्निवेशितः त्वमशेषां जातवीर्याणां पुनरेवोत्पतिष्यतां पातालस्य प्रमेयस्य द्वारमावृत्य तिष्ठसि तिर्यगूर्ध्वमधश्चैव शक्तिस्ते शैलवर्धितुं तस्मात् सञ्चोदयामि त्वामुत्तिष्ठ नगसत्तमा स एष कपिशार्दूलस्त्वामुपैष्यति वीर्यवान् हनुमान् रामकार्यार्थं भीमकर्मा क्षमाप्लुतः अस्य साह्यं मया कार्यमिक्ष्वाको हितवर्तिनः मम हीक्ष्वाकवः पूज्याः परं पूज्यातमास्तव कुरु साचिव्यमस्माकं न नः कार्यमतिक्रमेत् कर्तव्यमकृतं कार्यं सतां मन्युमुदीरयेत् सरिदादूर्ध्वमुत्तिष्ठ तिष्ठत्वेष कपिस्तु ये अस्माकमतिथिश्चैव पूज्यश्च प्रवदाम्बरः चामीकरमहानाभ देवगन्धर्वसेवितः हनुमान् स्त्वविश्रान्तस्ततः शेषं गमिष्यति काकुस्थस्यानशंसं च मैथिल्याश्च विवासनं श्रमं च प्लवगेन्द्रस्य समीक्ष्योत्थातुमर्हसि हिरण्यनाभो मैनाको निशम्य लवणाम्भसः उत्पपातजलात्तूर्णं महाद्रुमलतायुतः स सागरजलं भित्त्वा बभूवाभ्युत्थितस्तदा यथा जलधरं भित्त्वा दीप्तरश्मिर्दिवाकरः स महात्स्वामुहूर्तेन पर्वतः सलिलावृतः दर्शयामास शृङ्गाणि सागरेण नियोजितः शातकुम्भमयैः शृङ्गैः सकिन्नरमहोरगैः आदित्योदयसङ्काशैरालिखद्भिरिवाम्बरं तप्तजाम्बूनदैः शृङ्गैः पर्वतस्य समुत्थितैः आकाशं शस्त्रसङ्काशमभवत् काञ्चनप्रभं जातरूपमये शृङ्गैर्भ्राजमानैः स्वयं प्रभैः आदित्यशतसङ्काशः सोऽभवद्गिरिसत्तमः तमुत्थितमसङ्गेन हनुमानग्रतस्थितं मध्ये लवणतोयस्य विघ्नोऽयमिति निश्चितः स तमुच्छ्रितमत्यर्थं महावेगो महाकपिः उरसा पातयामास जीमूतमिव मारुतः स तथा पातितस्तेन कपिना पर्वतोत्तमः बुद्ध्वा तस्य कपिर्वेगं जहर्ष च ननाद च तमाकाशकतं वीरमाकाशे समुपस्थितः प्रीतो हृष्टमनावाक्यमब्रवीत् पर्वतः कपिं मानुषं धारयन् रूपमात्मनः शिखरे स्थितः दुष्करं कृतवान् कर्म त्वमिदं वानरोत्तमा निपत्य मम शृङ्गेषु विश्रमस्व यथा सुखं राघवस्य कुले जातैरुदधिः परिवर्धितः सत्वां रामहिते युक्तं प्रत्यर्चयति सागरः कृते च प्रतिकर्तव्यमेष धर्मः सनातनः सोऽयं त्वत्प्रतिकारार्थी त्वत्तः सम्मानमर्हति त्वन्निमित्तमनेनाहं बहुमानप्रचोदितः योजनानां शतं चापि कपिरेष क्षमाप्लुतः तव जानुषु विश्रान्तः शेषं प्रक्रमतामिति तिष्ठत्वं हरिशार्दूला मयि विश्रम्य गम्यतां
तदिदं गन्धवत्स्वादु कन्दमूलफलं बहु तदा स्वाद्य हरिश्रेष्ठ विश्रम्यश्वो गमिष्यसि अस्माकमपि सम्बन्धः कविमुख्यत्वयास्ति वै प्रख्यातस्त्रिषु लोकेषु महागुणपरिग्रहाः वेगवन्तः प्लवन्तो ये प्लवगा मारुतात्मजा तेषां मुख्यतमं मन्ये त्वामहं कविकुञ्जरा अथितिः किल पूजारः प्राकृतोऽपि विजानता धर्मं जिज्ञासमानेन किं पुनर्यादृशो भवान् त्वं हि देववरिष्ठस्य मारुतस्य महात्मनः पुत्रस्तस्यैव वेगेन सदृशः कपिकुञ्जरा पूजिते त्वयि धर्मज्ञ पूजां प्राप्नोति मारुतः तस्मात् त्वं पूजनीयो मे शृणु चाप्यत्र कारणं पूर्वं कृतयुगे ताता पर्वताः पक्षिणो भवन् ते जग्मिर्धिषः सर्वा गरुडानिलवेगिनः ततस्तेषु प्रयातेषु देवसङ्गाः सहर्षिभिः भूतानि च भयं जग्मुः तेषां पतनशङ्कया ततः क्रुद्धः सहस्राक्षः पर्वतानां शतक्रतुः पक्षांश्चिच्छेद्य वज्रेण तत्र तत्र सहस्रशः स माम् उपगतः क्रुद्धो वज्रमुद्यम्य देवराट् ततोऽहं सहसा क्षिप्तः श्वसनेन महात्मना अस्मिन् लवणतो ये च प्रक्षिप्तः प्लवगोत्तमा गुप्तपक्षमसम्मग्रश्च तव पित्राभिरक्षितः ततोऽहं मानयामि त्वामन्यो हि मम मारुतः त्वया मे ह्येष सम्बन्धः कविमुख्यमहागुणः अस्मिन्नेवं गते कार्ये सागरस्य ममेव च प्रीतिं प्रीतिमनाः कर्तुं तमर्हसि महाकवे श्रमं मोक्षे पूजां च गृहाण कपिसत्तमा प्रीतिं च बहुमन्यस्व प्रीतोऽस्मि तव दर्शनात् एवमुक्तः कपिश्रेष्ठः तन्नगोत्तममब्रवीत् प्रीतोऽस्मि कृतमातिथ्यं मन्युरेषोपनीयतां त्वरते कार्यकालो मे ह्यहश्च व्यतिवर्तते प्रतिज्ञा च मया दत्ता न स्थातव्यमिहान्तरा इत्युक्त्वा पाणिना शैलमालभ्य हरिपुङ्गवः जगामाकाशमाविश्य वीर्यवान् प्रहसन्निव स पर्वतसमुद्राभ्यां बहुमानादवेक्षितः पूजितश्चोपपन्नाभिः आशेभिरनिलात्मजः अथोर्ध्वं दूरमुत्पत्य हित्वा शैलमहार्णवौ पितुः पन्थानमास्थाय जगाम विमलेऽम्बरे ततश्चोर्ध्वगतिं प्राप्य गिरिं तमवलोकयन् वायुसूनुर्निरालम्बे जगाम विमलेऽम्बरे तद्वितीयं हनुमतो दृष्ट्वा कर्म सुदुष्करं प्रशंसुः सुराः सर्वे सिद्धाश्च परमर्षयः देवताश्चाभवन्नरिष्ठस्तत्रास्तस्य कर्मणा काञ्चनस्य सुनाभस्य सहस्राक्षश्च वासवः उवाच वचनं श्रीमान् परितोषात् सगद्गदं सुनाभं पर्वतश्रेष्ठं स्वयमेव शचीपतिः हिरण्यनाभशैलेन्द्रपरितुष्टोऽस्मि ते भृशम् अभयन्ते प्रयच्छामि तिष्ठ सौम्य यथा सुखं साह्यं कृतं त्वया सौम्या विक्रान्तस्य हनूमतः क्रमतो योजनशतं निर्भयस्य भये सति रामस्येष हितायैव याति दाशरथेर्हरिः सत्क्रियां कुर्वता तस्य तोषितोऽस्मि भृशं त्वया ततः प्रहर्षमगवद्विपुलं पर्वतोत्तमः देवतानां पतिं दृष्ट्वा परितुष्टं शतक्रतुं स वै दत्तवरशैलो बभूवावस्थितस्तदा हनूमांश्च मुहूर्तेन व्यतिचक्रामसागरं ततो देवाश्च गन्धर्वाः सिद्धाश्च परमर्षयः अब्रुवन् सूर्यसङ्काशां सुरसां नागमातरम् अयं मातात्मजः श्रीमान् प्लवते सागरोपरि हनूमान्नाम तस्य त्वं मुहूर्तं विघ्नमाचरा राक्षसं रूपमास्थाय सुघोरं पर्वतोपमं तं श्राकराळं पिङ्गाक्षं वक्त्रं कृत्वा नभस्पृशं बलमिच्छामहे ज्ञातं भूयश्चास्य पराक्रमं त्वां विजेष्यत्युपायेन विषादं वा गमिष्यति एवमुक्त्वा तु सा देवी देवतैरभिसत्कृता समुद्रमध्ये सुरसा बिभ्रति राक्षसं वपुः विकृतं च विरूपं च सर्वस्य च भयावहं प्लवमानं हनुमन्तमावृत्येत भुवाचः मम भक्ष्यः प्रदिष्टस्त्वमीश्वरैर्वानरषभा अहं त्वां भक्षयिष्यामि प्रविशेदं ममाननरम् एवमुक्तः सुरसयः प्राञ्जलिर्वानरषभः प्रहृष्टवदनः श्रीमान् सुरसां वाक्यमब्रवीत् रामो दाशरथि श्रीमान् दुर्विष्टो दण्डकावनम् लक्ष्मणेन सह भ्रात्रा वैदेह्या चापि भार्यया अन्यकार्यविषक्तस्य बद्धवैरस्य राक्षसैः तस्य सीता हृता भार्या रावणेन यशस्विनी तस्याः सकाशं दोतोऽहं गमिष्ये रामशासनात् कर्तुमर्हसि रामस्य साह्यं विषयवासिनी अथवा मैथिलीं दृष्ट्वा रामं चाक्लिष्टकारिणम्
आगमिष्यामि ते वक्त्रं सत्यं प्रतिशृणोमि ते एवमुक्त्वा हनुमता सुरसा कामरूपिणी अब्रवीन्नातिवर्तेन्मां कश्चिदेशवरो मम तं प्रयान्तं समुद्वीक्ष्य सुरसा वाक्यमब्रवीत् फलं जिज्ञासमाना वै नागमाता हनुमतः प्रविश्य वदनं मेत्य गन्तव्यं मानरोत्तमा वर एष पुरा दत्तो मम धात्रे दिशत्वरा व्यादाय वक्त्रं विपुलं स्थिता सा मारुतेः पुरः एवमुक्तः सुरसया क्रुद्धो वानरपुङ्गवः अब्रवीत् कुरु वै वक्त्रं येन मां विषयिष्यसे इत्युक्त्वा सुरसां क्रुद्धो दशयोजनमायतां दशयोजनविस्तारो बभूव हनुमांस्तदा तं दृष्ट्वा मेघसङ्काशं दशयोजनमायतं चकार सुरसाभ्यासं विंशद्योजनमायतं तद्दृष्ट्वा व्यादितं चास्यं वायुपुत्रः सुबुद्धिमान् दीर्घजिह्वं सुरसया सुघोरं नरकोपमम् स संक्षिप्यात्मनः कायं जीमूत इव मारुतिः तस्मिन् मुहूर्ते हनुमान् बभूवाङ्गुष्ठमात्रकः सोऽभिपत्याशु तद्वक्त्रं निष्पत्य च महाजवः अन्तरिक्षे स्थितः श्रीमानिदं वचनमब्रवीत् प्रविष्टोऽस्मि हिते वक्त्रं दाक्षायणि नमोऽस्तु ते कमिष्ये यत्र वैदेही सत्यश्चासीद्वरस्तव तं दृष्ट्वा वदनान्मुक्तं चन्द्रं राहुमुखादिवा अब्रवीत् सुरसा देवी स्वेन रूपेण वानरम् अर्थसिद्धैर्हरिश्रेष्ठ गच्छ सौम्य यथा सुखं समानयस्व वैदेहीं राघवेण महात्मना तत्ततीयं हनुमतो दृष्ट्वा कर्मसु दुष्करं साधु साध्विति भूतानि प्राशाशं सुस्तदा हरिं जगामाकाशमाविश्य वेगेन गरुडोपमः सेविते वारिधाराभिः पदकैश्च निषेविते चरिते कैशिकाचार्यैरैरावत निषेविते सिंहकुञ्जरशार्दूलपतगोरगवाहनैः विमानैः सम्पतिद्भिश्च विमलैः समलङ्कृते वज्राणि समागातैः पावकैरुपशोभिते कृतपुण्यैर्महाभागैः स्वर्गजिद्भिरलङ्कृते वहता हव्यमत्यर्थं सेविते चित्रभानुना ग्रहनक्षत्रचन्द्रार्कतारागणविभूषिते महर्षिगणगन्धर्वनागयक्षसमाकुले विविक्ते विमले विश्वे विश्वावसुनिषेविते देवराजगजाक्रान्ते चन्द्रसूर्यपथे शिवे विताने जीवलोकस्य वितते ब्रह्मनिर्मिते बहुशः सेविते वीरैर्विद्याधरगणैर्वरैः जगामवायुमार्गे च गरुत्मानिव मारुतिः हनुमान्मेघजालानि प्रकर्षन् मरुतो यथा कालागरु सर्वाणि रक्तपीतसितानि च कपिनाकर्ष्यमाणानि महाभ्राणि चकाशिरे प्रविशन्नभ्रजालानि निष्पतंश्च पुनः पुनः प्रावृषीन्दुरिवाभाति निष्पतन् प्रविशंस्तदा प्रदर्श्यमानः सर्वत्र हनुमान् मारुतात्मजः भजेम्बरं निरालम्बं लम्बपक्ष इवाद्रिराट प्लवमानं तु तं दृष्ट्वा सिंहिका नाम राक्षसी मनसा चिन्तयामास प्रवृद्धा कामरूपिणी आद्य दीर्घस्य कालस्य भविष्याम्यहमाशिता इदं मे महत्सत्त्वं चिरस्य वशमागतम् इति सञ्चिन्त्य मनसा छायामस्य समाक्षिपत् छायायां गृह्यमाणायां चिन्तयामास वानरः समाक्षिप्तोऽस्मि सहसा पङ्गूकृतपराक्रमः प्रतिलोमेन मातेन महानौरिव सागरे तिर्यगूर्ध्वमधश्चैव वीक्षमाणस्ततस्तत्कपिः तदर्श स महत्सत्त्वमुत्थितं लवणाम्भसः तद्दृष्ट्वा चिन्तयामास मारुतिर्विकृताननं कपिराजेन कथितं सत्त्वमद्भुतदर्शनं छायाग्राहि महावीर्यं तदिदं नात्र संशयः सतां बद्ध्वार्थतत्त्वेन सिंहिकां मतिमान् कपिः व्यवर्धत महाकायः प्रावृषीव बलाहकः तस्य सा कायमुद्वीक्ष्य वर्धमानं महाकपेः वक्त्रं प्रसारयामास पातालान्तरसन्निभं घनराजीव गर्जन्ति वानरं समभिद्रवत स ददर्श ततस्तस्य विवृतं सुमहन्मुखं कायमात्रं च मेधावी मर्माणि च महाकपिः स तस्या विवृते वक्त्रे वज्रसंहननः कपिः संक्षिप्य मुहुरात्मानं निपपात महाबलः अस्येतस्या निमज्जन्तं ददृढुः सिद्धचारणाः ग्रास्यमानं यथा चन्द्रं पूर्णं पर्वाणि बाहुना ततस्तस्य नखैस्तीक्ष्णैर्मर्माण्युत्कृत्य वानरः उत्पपाथात वेगेन मनःसम्पादविक्रमः तान् दृष्ट्वा च धृत्या च दाक्षिण्येन निपात्यः स कपिप्रवरो वेगाद् ववृद्धे पुनरात्मवान् हृतहृत्सा हनुमता पपाता विधुराम्भसि स्वयंभुवेव हनुमान् सृष्टस्तस्या विनाशने तां हतां वानरेणाशु पतितां वीक्ष्य सिंहिकां भूतान्याकाशचारिणी तमूचुः प्लवगोत्तमं भीममद्य कृतं कर्म महत्सत्त्वं त्वया हतं साधयार्थमभिप्रेतमरिष्ठं प्लवतां मरा
यस्य त्वेतानि चत्वारि वानरेन्द्र यथा तव स्मृतिर्धृतिर्मतिर्दाक्ष्यं स कर्मसु न सीदति सतैः सम्भावितः पूज्यैः प्रतिपन्नप्रयोजनः जगामाकाशमाविश्य पन्नगाशनवत्कपिः प्राप्तभूयिष्ठपारस्तु सर्वतः प्रतिलोकयन् योजनानां शतस्यान्ते वानराजिं ददर्श च पतन्नेव विविधद्रुमभूषितं द्वीपं शाखामृगश्रेष्ठमलयोपवनानि च सागरां सागरानूपं सागरानूपजान् द्रुमान् सागरस्य च पत्नीनां मुखान्यपि विलोकयन् स महामेघसङ्काशं समीक्ष्यात्मानमात्मवान् निरुन्धतमिवाकाशं चकारमतिमान् मतिं कायवृद्धिं प्रवेगं च मम दृष्ट्वैव राक्षसाः मयि कौतूहलं कुर्युः इति मेने महाकपिः ततश्शरीरं संक्षिप्य तन्महीधरसन्निभं पुनः प्रकृतिमापेदे वीतमोह इमात्मवान् तद्रूपमतिसंक्षिप्य हनुमान् प्रकृतिस्थौ स्थितः त्रीन् क्रमानिव विक्रम्य बलवीर्यहरो हरिः स चारुनानाविधरूपधारी परं समासाद्य समुद्रतीरं परेरशक्यं प्रतिपन्नरूपः समीक्षितात्मा समवेक्षितार्थः ततश्च लम्बस्य गिरेः समृद्धे विचित्रकूटे निमपातकूटे सकेतकोद्दालकनारिकेले महाद्रिकूटप्रतिमो महात्मा ततस्तु सम्प्राप्य समुद्रतीरं समीक्ष्य लङ्कां गिरिमूर्धमूर्ध्नि कपिस्तु तस्मिन्निपपातपर्वते विधूय रूपं व्यथयन्मृगद्विजान् स सागरं दानवपन्नगायुतं बलेन विक्रम्य महोर्मिमालिनं निपत्यतीरे च महोदधेस्तथा ददश्च लङ्कामरावतीमिव इत्यार्षे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रकायां संहितायां सुन्दरकाण्डे सागरलङ्घनं नाम प्रथमः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।